ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य 37 पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् पाठे अस्माभिः अर्थवदग्रहणेनानर्थकस्य इति काचित् परिभाषा पठिता। एषा परिभाषा तत्र प्रादुहोढोढ्येषैष्येषु इति वार्तिके पठितः यः द्वितीयः ऊढशब्दः तत् ऊढशब्दसम्बद्धः विचारः अनया परिभाषया कश्चन उपस्थाप्यते। अत्र अस्माभिः दृष्टं यत् क्तान्तः यः ऊढशब्दः वः धातोः क्तप्रत्ययान्तः यः ऊढशब्दः तस्मिन् परतः एव प्र ऊढ इत्यवस्थायां गुणं प्रबाध्य वृद्धिरेकादेशो भवति इति। यत्र तु अयमेव ऊढशब्दः ऊढवान् अथवा ऊढवत्, ऊढवान् इत्यस्य मूलप्रातिपदिकम् ऊढवत्, ऊढवत् इति शब्दस्य एकदेशत्वेन यदा दृश्यते तर्हि तादृश ऊढवत् इति शब्दस्य एकदेशत्वेन ऊढशब्दः यः लब्धः वर्तते तस्मिन् ऊढशब्दे परतः तु वृद्धिर्न जायते, अतः प्रौढवान् इत्येव रूपं भवति। प्रौढवान् इति रूपं न भवति। कुतः? अर्थवदग्रहणे न अनर्थकस्य ग्रहणम्। वार्तिके गृहीतस्य ऊढिति क्तान्तस्य एव अर्थवत्वम्। स एव ऊढशब्दः ऊढवत् इत्यस्मिन् शब्दे एकदेशत्वेन यदि श्रुतः तर्हि तस्य तु अर्थवत्वं न, तस्य तु अनर्थकत्वमेव अस्ति। अतः वृद्धौ कर्तव्यायां केन प्रादुहोढोढ्येषैष्येषु इत्यनेन वार्तिकेन वृद्धौ कर्तव्यायां तत्र अनर्थक ऊढशब्दप्रसङ्गे वृद्धिविधानं न प्रवर्तते। अथवा वृद्धौ कर्तव्यायाम् अनर्थकः ऊढशब्दः नैव ग्राह्यः, सार्थकः ऊढशब्दः एव ग्राह्यः। कश्चन समग्रः शब्दः अर्थवान् भवति, तस्य शब्दस्य कश्चन एकदेशः अर्थवान् न भवति इत्यतः तत्र ग्रन्थकारेण व्रश्च इति सूत्रे राजेः पृथक् भ्राजिग्रहणं ज्ञापकं भवति अस्याः परिभाषायाः उत्पत्तौ इति अस्माकं कृते उक्तं। वयम् अस्माभिः सह विचारः च विस्तरेण पठितः। व्याख्यात्रा तु भाष्यस्यैव प्रामाण्यं पुरस्कृत्य तत्र स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यत्र रूपग्रहणादेव एषः नियमः अथवा एषा परिभाषा सिद्धा भवति इति उक्तम्। ततः परम् अस्माभिः वार्तिके विद्यमानः तृतीयः शब्दः अपि स्वीकृतः ऊढि इति। तस्मिन् परतः अपि गुणं प्रबाध्य वृद्धेः विधानम् अस्माभिः दृष्टं। प्रौढिः इति रूपं साधितं। ततश्च एष एष्य इति शब्दद्वये काचित् विशिष्टा व्यवस्था दृष्टा। गणत्रये इषधातुः पठ्यते, ततः घञ् सति एष शब्दः सिद्ध्यति अकारान्तः, ण्यति प्रत्यये च सति एष्य इति शब्दः सिद्ध्यति अकारान्तः।
अतः अत्र एतादृश एष अथवा एष्य इति शब्दे परतः अपि वृद्धिरेकादेशः भवति यदि एतत् शब्दद्वयं क्रमशः प्र इत्यस्मात् परतः भवति तर्हि। पुनश्च वृद्धिरहितम् अपि रूपद्वयं भवति प्रेषः प्रेष्यः इति, परन्तु तत्र धातुभेदः। तत्र इष इति धातुः न, तत्र ईष इति धातुः भवति। ईष इति धातुः लघुपदः न भवति, अपि तु दीर्घोपदः एव भवति इति कृत्वा तत्र लघुपदगुणाभावात् एष शब्दः एव न सिद्धः भवति, न च एष्य शब्दः सिद्धः भवति। ईष इत्येव शब्दः अकारान्तः सिद्धः भवति घञं कृत्वा, ईष्य इति च ण्यतप्रत्ययान्तश्च अकारान्तः शब्दः सिद्धः भवति। तादृश नाम प्र इत्यस्मात् परतः तादृश ई शब्दे परतः अथवा तादृश ईश इति शब्दे परतः अर्थात् प्र ईश इति स्थितौ अपि च प्र ईष्य इति स्थितौ वृद्धिर्न भवति, गुण एव भवति आद्गुणः इत्यनेन। कुतः? यतः वार्तिके तु ईशशब्दः ईष्य वा शब्दः न पठितः, वार्तिके तु एष शब्दः एष्य इति च शब्दः पठितः वर्तते। अतः इति एतावान् कश्चन विशेषः अस्माभिः गतपाठे पठितः। अस्मिन् एव विचारे एष शब्दविषये एष्य शब्दविषये च तत्र व्याख्यागतः कश्चन विचारः अवशिष्टः वर्तते। सः विचारः अस्माभिः नाम पङ्क्तिद्वयमेव अन्ते, तत्पङ्क्तिद्वयम् इदानीं व्याख्यास्यते। एवञ्च अच्सन्धिप्रकरणस्य 38 पाठः अधुना आरब्धः भवति। किमुक्तं तत्र पश्यन्तु। गतपाठस्य अन्तिमा पङ्क्तिः एवम् आसीत् व्याख्यायाः, तयोस्तु एतद्वार्तिके ग्रहणाभावात् तयोः परतः वृद्ध्यभावे आद्गुणः इति गुणे प्रेषः प्रेष्य इति रूपद्वयम् अस्ति इत्यर्थः। इतः अग्रे किं कथयति? एष शब्दसाहचर्यात् एष्य शब्दः अपि कृदन्तः एव गृह्यते इति। नाम एष शब्दः कृदन्तः एव गृह्यते। कुतः? साहचर्यात्। कुतः एष शब्दः कृदन्तः सिद्ध्यति? अतः तत्र सहचरितयोः सहचरितस्यैव ग्रहणम् इति कश्चन न्यायोऽपि अस्ति। नाम एष शब्दः कृदन्तः गृहीतः खलु, अतः कृदन्तस्य साहचर्यं वर्तते, सामीप्यं वर्तते। कस्य? एष्य इति शब्दस्य। अतः एष्य शब्दः अपि अत्र ण्यत् इति कृतप्रत्ययान्तः एव गृह्यते। एवं खलु? तेन अग्रे कथयति तिङन्ते च न वृद्धिः। कुतः? एष्य इति क्रियापदं तत्र तिङन्तमपि सिद्ध्यति। एवं खलु? तत्र अस्माकं दिवादिः धातुः अस्ति खलु, ईष इति धातुः। तस्य धातोः लोटलकारे मध्यमपुरुषे एकवचने एष्य इत्यपि क्रियापदं सिद्ध्यति। तत्र आङ् उपसर्गपूर्वकात् इष धातोः तत्र एष्य इति क्रियापदं भवितुम् अर्हति। अतः तत्र तादृशम् एव नाम तादृशं क्रियापदम् अत्र न कर्तव्यं। क्व? एष्य इत्यनेन तिङन्तं न ग्राह्यं, परन्तु कृदन्तम् एव ग्राह्यम्। एष्य इति एकः शब्दः अस्माभिः कृदन्तत्वेन साधितः। एवं खलु? तत्र ण्यत् प्रत्ययः कृतः,
लघुपदगुणश्च कृतः। अत्र तु इषधातुः वर्तते, एवं खलु। तस्य लोटि अयं प्रयोगः भवति। प्रेष्य, अग्नये प्रेष्य दूतं, तत्र उपसर्गपूर्वकात् एष्य इति शब्दे परतः, इति क्रियापदे परतः तत्र वृद्धिः न भवति। कुतः? तत्र पररूपम् एव भवति, एवं किल। तत्र पररूपत्वात् प्रेष्य इत्येव क्रियापदं तत्र सिद्धं भवति इत्यर्थः। इष गतौ दिवादिस्थः एव अत्र धातुः भवति, श्यन् विकरणप्रत्ययः तत्र भवति। तत्र इष्यति, इष्यतः, इष्यन्ति इति लट्लकारे रूपाणि भवन्ति। लोट्लकारे तु इष्यतु, इष्यताम्, इष्यन्तु, इष्य तत्र मध्यमपुरुषस्य एकवचने इष्य इति प्रयोगः भवति। तत्र आङ् उपसर्गः योजितश्चेत् एष्य इति भवति। ततः अपि प्र इति उपसर्गः यदि आङ् इति उपसर्गयोजनेन आ इष्य एष्य इति भवति, गुणः भवति। ततः परं प्र एष्य इत्यवस्थायां तत्र गुणः भवति, नाम आङ् परकत्वम् अस्ति इति कृत्वा ओमाङ्गोश्च ओमियाङि चात्परे पूर्वपरयोः गुण एकादेशः भवति, प्रेष्य इति रूपं भवति। अतः एषः सम्पन्नः एष्य इति शब्दः अथवा एष्य इति क्रियापदं यद् वर्तते तत्तु अत्र वार्तिके न गृह्यते। कुतः? तत्र कृदन्तस्य साहचर्यात् एष इति शब्दः तत्र कृदन्तः पठितः। एष इति क्रियापदं न भवति कदापि, कृदन्तः पठितः। अतः कृदन्तस्य अस्य साहचर्यात् अत्र एष्य इति शब्दः अपि ण्यत् प्रत्ययान्तः कृदन्तः एव ग्राह्यः, न तु ईषधातोः क्रियापदम् इत्यर्थः। एवं खलु। अतः प्रेष्य इत्येव क्रियापदं भवति इति। समीचीनं। तत्र तर्हि भवन्तः एवमपि शङ्कां कर्तुं शक्नुयुः, कुतः वयम् अत्र एष्य इति क्रियापदमेव स्वीकुर्मः? क्रियापदं स्वीकृत्य अत्र एष इति साहचर्यात् क्रियापदमेव तस्यापि क्रियापदत्वम् एव वयम् अत्र आरोपयामः। नाम यथा एष इति कृदन्तम् अस्ति, कृदन्तेन साहचर्यात् एष्य इति कृदन्तमेव स्वीक्रियते इति यथा उच्यते, तथा प्रेष्य इति क्रियापदस्य साहचर्यात् एष इति अपि क्रियापदमेव स्वीकुर्याम इति जिज्ञासा, नाम विपरीता जिज्ञासा स्यात् इति चेत् सा जिज्ञासा एव नास्ति। तर्हि कुतः? जिज्ञासा भवितुम् अर्हति, परन्तु असङ्गता जिज्ञासा। कुतः? यतः एष इति क्रियापदं न भवति, एष्य इति क्रियापदं भवति। यदि एष इत्यपि क्रियापदं भवति स्म तदा तु कश्चन अत्र नियमः विशिष्टः वक्तुं शक्यते स्म, परन्तु एष इति क्रियापदं न भवति, एष इति तु शब्दः एव भवति। एष्य इति क्रियापदं भवितुम् अर्हति, परन्तु तत्तु अत्र न गृह्यते। अत्र तु एष इत्येव तत्र नाम इति कृदन्तस्य साहचर्येण एष्य इत्येव तत्र एष्य इत्यपि तत्र कृदन्तमेव ग्राह्यम् इति विषयः स्फुटः भवति इति एतावान् विशेषः प्रादुहोढोढ्येषु इति वार्तिकस्थः वर्तते। वृद्धिविधानस्य एव अग्रिमे क्रमे अन्यत् वार्तिकं भवति, ऋते च तृतीया समासे इति। तत्र वार्तिकस्य पदपरिचयः इत्थं भवति। ऋते इति सप्तमी विभक्तेः एकवचनं भवति। यद्यपि ऋते इति एकारान्तम् अव्ययम् अपि भवति, तन्न अत्र ऋत इति क्तान्तशब्दः यः वर्तते तस्य सप्तमी विभक्तेः एकवचनान्तः प्रयोगः भवति ऋते इति। च इति अव्ययपदम् अस्ति एव, तृतीया समासे इति सप्तमी विभक्तेः एकवचनं भवति इति। तृतीया समासः
अथवा तृतीया तत्पुरुषसमासः तृतीया समासः। उत्तरपदलोपसमासः अपि अस्मिन् पदे अवगन्तुं शक्नुमः। तत्र तृतीया तत्पुरुषसमासः अपि अस्मिन् पदे वयं वक्तुं शक्नुमः। कस्मिन् पदे? तृतीया समासे इति। अथवा तृतीया निमित्तः समासः तृतीया समासः इत्यपि उत्तरपदलोपः आश्रयितुं शक्यते। नाम तत्पुरुषस्यैव भेदविशेषः। तत्पुरुषस्य बहवः भेदाः, उपभेदाः, प्रभेदाः अस्माभिः पठिष्यन्ते तत्पुरुषप्रकरणे। तत्र कर्मधारयः, द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पञ्चमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः एवं भवति खलु। अतः सः तत्पुरुषः अत्र विवक्षितः केन? तृतीया समासे इत्यनेन। परन्तु तृतीया तत्पुरुषः एव विवक्षितः। समीचीनं। वार्तिकस्य अर्थं कुर्वन् कथयति तत्र ग्रन्थकारः, व्याख्याता कथयति। किं कथयति? तृतीया समासे अकारात् ऋतशब्दे परे। अकारात् कुतः? यतः अत्र तदेव आदुगुणः इत्यस्मात् आत् इत्यनुवर्तते, एवं किल। तृतीया समासे अकारात् ऋतशब्दे परे, नाम अकारात् यदा ऋत इति शब्दः यदा परतः भवति, ऋगतौ इति धातुः भवति, तस्मात् कः धातुः? ऋगतौ इति धातुः, तस्मात् क्तप्रत्यये सति ऋत इति शब्दस्य सिद्धिर्जायते। समीचीनं। तादृश ऋत् इति अकारान्ते शब्दे परतः। कस्मात् परतः यतः सः भवति शब्दः? अकारात् अथवा अकारान्तात् शब्दात् च परतः। तर्हि पूर्वपरयोः वृद्धिः स्यात् इति अर्थः वर्तते। कस्य? ऋते च तृतीया समासे इत्यस्य वार्तिकस्य। तत्र मूले किमुक्तं पश्यन्तु। सुखेन ऋतः सुखार्थः कथयति। सुखेन ऋतः इति विग्रहप्रदर्शनम् इति, नाम विग्रहस्य प्रदर्शनम् इदं वर्तते, तावदेव। नाम यथा समासस्य काचित् परिपाटी भवति खलु, लौकिकविग्रहः, ततः अलौकिकविग्रहः, एवं किल। तद्वत् अत्रापि एषः विग्रहः प्रदर्शितः। अतः सुखेन ऋतः इति विग्रहः प्रदर्श्यते। सुख टा ऋतसु इति अलौकिकविग्रहः, तृतीया समासः। स च समासविधानमपि अग्रे उच्यमानं वर्तते। सुप्सुपा इति कथयिष्यति अग्रे। नाम केन सूत्रेण समासः, तृतीया समासः केन सूत्रेण इति, एवं खलु। तर्हि सुखेन ऋतः इति विग्रहप्रदर्शनं कृतं। तदनन्तरं किं कथयति? ऋगतौ इति धातोः गत्यर्थाकर्मक एकं सूत्रं भवति। गत्यर्थाकर्मकश्लिषशिंस्थासवसजनरुहजीर्यतिभ्यश्च इति अग्रे पठिष्यते सूत्रं। तेन सूत्रेण कर्तरि क्तः, नाम कर्तृर्थे क्तप्रत्ययः भवति। कस्मात्? ऋ इति शब्दात्। समीचीनं। सुखेन ऋतः इत्यत्र सुखेन इत्यत्र सुखशब्दात् तृतीया विभक्तिः कथं? तस्यापि विधानं कथयति अग्रे। किं कथयति? प्रकृत्यादित्वा तृतीया। तत्र एकं वार्तिकं पठिष्यते कारकेषु। प्रकृत्यादिभ्य उपसङ्ख्यानं, प्रकृत्यादिगणः एव एकः क्रियते। तस्मिन् गणे पठिताः ये सन्ति शब्दाः, तेभ्यः शब्देभ्यः तृतीया विभक्तिः भवति इति तत्र वक्ष्यते। अतः प्रकृते अपि तेन एव वार्तिकेन तृतीया विभक्तिः अस्ति इति अवगन्तव्यम् इति अभिप्रायः। अग्रे कथयति सुप्सुपा इति समासः। सुप्सुपा अर्थात् तदेव सः सुपा केवलसमासः वर्तते इति कथयन् अस्ति एषः। नाम केवलसमासः अस्ति चेदपि तत्र तृतीयासमासः एषः वर्तते इति। तर्हि सुप्सुपा इत्यनेन यदि समासः उच्यमानः वर्तते एतेन केन व्याख्यात्रा, तर्हि प्रकृते तत्पुरुषः न इत्येव अस्माभिः चिन्तनीयम्, एवं खलु। तर्हि तृतीयान्तेन समासः तृतीयासमासः अथवा तृतीयया समासः तृतीयासमासः इति विग्रहः तत्र सामान्येन कर्तव्यः। यद्यपि तृतीयात् समासः इति व्यवहारः
तत्पुरुषसमासस्य कृतेपि अस्ति एव, परन्तु व्याख्यातारं पश्यामः यदि, सः तु अत्र केवलसमासमेव स्वीकुर्वन् वर्तते। एवं वा न वा? सुप्सुपा इति समासः इत्येव कथयन् अस्ति। नाम प्रकृते सुप्सुपा इति समासः केवलसमासः, यथा पूर्वं भूतः, भूतपूर्वः इति रूपं साधयामः, तत्र यः कोऽपि समासः न भवति। केवलसमासो नाम विशेषसंज्ञा विनिर्मुक्तः यः भवति, सः समासः केवलसमासः भवति। नाम यस्य अव्ययीभावः, तत्पुरुषः, द्वन्द्वः, बहुव्रीहिः इत्याद्येवं रूपेण यस्य काचित् विशिष्टा संज्ञा न भवति, सः समासः केवलसमासः भवति। स च समासः सहसुपा इत्यनेन सूत्रेण भवति। सहसुपा इत्यस्मात् इत्यत्र सुप् इति अनुवर्तते, अतः तत्र सहसुपा इत्यस्यापि योगविभागः क्रियते। तत्र द्वितीयं सूत्रं यद् भवति सुपा, तत्र सुप् इति अनुवर्तनेन सुप्सुपा इत्युच्यते। यद्यपि सुप्सुपा इति सूत्रं नास्ति इति स्मरन्तु, सूत्रं तु सहसुपा इति वर्तते, परन्तु सहसुपा इत्यत्र विभक्तं यत् सूत्रं, नाम तस्य सूत्रद्वयं यत् कृतं सुपा इति, तत्र सुप् इति इत्यस्य अनुवर्तनेन सुप्सुपा इति सिद्धं भवति। सुप्सुपा इति नाम अस्मिन् विषये वयं समासप्रकरणे पठिष्यामः। अपि च किमर्थं सहसुपा इत्यस्य योगविभागः क्रियते इत्यस्यापि प्रयोजनं वयं समासप्रकरणे एव द्रक्ष्यामः, तत्र स्फुटीभविष्यति। अस्तु, तर्हि सुप्सुपा इति यदि व्याख्याता कथयन् अस्ति, तर्हि व्याख्यातुः अनुसारेण अत्र केवलसमासः वर्तते। तस्मिन् केवलसमासे अपि तृतीयान्तेन सह उत्तरपदस्य कस्यचित् समासः क्रियमाणः वर्तते। अतः तत्पुरुषः अत्र इति तु व्याख्यातारं दृष्ट्वा कथयितुं न शक्नुमः। सुप्सुपा इति केवलसमासव्यवहाराय प्रयोगः भवति अतः। अस्तु, एवं तर्हि प्रातिपदिकसंज्ञा सुब्लुक् सुख ऋत इति खलु लभ्यते, समासादिकं सर्वं विधाय। तस्याम् अवस्थायां कथयति अग्रे किं, सुख ऋत इति स्थिते गुणे प्राप्ते अनेन वृद्धिः, नाम सुखऋत यथा कृष्णऋद्धिः इति खलु प्रयोगः पठितः पूर्वं। कृष्णर्धिः तत्र पूर्वपरयोः स्थाने, नाम अ ऋ अनयोः स्थाने उरण्डपरः इति परिभाषाबलात् अर् इति एकादेशः भवति स्म किल। अतः यथा कृष्णर्धिः भवति तद्वत् सुखर्तः इति तु न भवति। कुतः? वाङ्मये तथा प्रयोगः नास्ति। अतः वाङ्मये स्थितस्य एव अन्वाख्यानं तत्र व्याकरणशास्त्रेण क्रियते। अतः सुखऋत इत्यत्र गुणः न, अपि तु वृद्धिरेव भवति। नाम गुणः प्राप्तः, परन्तु गुणं प्रबाध्य अत्र वृद्धिः प्रवर्तते। अतः एव उक्तवान् इति गुणे प्राप्ते अनेन वृद्धिः। अनेन नाम एतेन तृतीया ऋते च तृतीया समासे इत्यनेन वार्तिकेन वृद्धिः भवति। आकारः लभ्यते वृद्धिवर्णेषु त्रिषु स्थानसाम्यात् आ इति लभ्यते, परन्तु स्थानिनौ द्वौ आ अपि च ऋ, यतः पूर्वपरयोः स्थाने आदेशः कर्तव्यः अस्ति, तर्हि द्वयोः एकस्यैव स्थानिनः उच्चारणस्थानसाम्यं वर्तते, अपरस्य तु उच्चारणस्थानसाम्यं नास्ति। अतः तत्र रपरत्वं भवति उरण्रपरः इति परिभाषाबलात्। उः स्थाने यः अण्, सः रपरसन्नेव प्रवर्तते इति नियमात्। अतः प्रकृते अ ऋ अनयोः द्वयोः अपि स्थाने योऽयम् एकादेशः भवति सः आर् इति एकादेशः भवति। अतः सुख् आर् त मेलनेन सुखार्त इति रूपं सिद्धं भवति। एवं किल। ततः एतावान् विषयः अत्र स्पष्टः भवति। अग्रे कश्चन विशेषः अत्र उच्यमानः वर्तते। व्याख्यात्र कथयति, समासग्रहणस्य उदाहृतविग्रहवाक्यमेव प्रत्युदाहरणं दर्शितप्रायमिति तृतीया इति अंशस्य प्रयोजनं पृच्छति इति। नाम समासग्रहणं तृतीया समासे इति खलु उच्यते। ऋते च तृतीया समासे इति खलु उच्यते।
तर्हि समासग्रहणं किमर्थं तत्र ऋते च समासे इत्येव खलु वक्तुं शक्यते। समासः नाम यः कोऽपि समासः भवतु, नाम नाम सुखार्थः इत्यत्र समासः अस्ति एव खलु। तृतीयासमासः इति विशेषेण कुतः वक्तव्यं? तृतीया ऋते च समासे इत्येव खलु वक्तव्यम्। अतः कथयति किं, समासग्रहणस्य उदाहृतविग्रहवाक्यमेव प्रत्युदाहरणं दर्शितप्रायम् एवं खलु। नाम विग्रहवाक्यं यदस्ति, किं विग्रहवाक्यं वर्तते, सुखेन ऋतः किल। इदं विग्रहवाक्यमेव तत्र प्रत्युदाहरणं भवति, सुखेन ऋतः। नाम विग्रहे न भविष्यति, सुखेनार्तः इति वृद्धिविधानं कर्तुं न शक्यते, समासः एव तत्र अपेक्षितः। समासे एव तत्र वृद्धिः भवति। सुखेन ऋतः इति समासः नास्ति, पृथक् पृथक् पदद्वयं वर्तते, तत्र केवलं सन्धिकार्यं कर्तव्यं चेत् तत्र वृद्धिः न भवति, परन्तु समासः आवश्यकः वर्तते। विग्रहवेलायां यथा सुखेन ऋतः इति विग्रहावस्थायामपि सुखेन इत्यत्र नकारात् परतः अकारः अस्ति एव, ततः परश्च ऋत् इति शब्दः अस्ति एव, परन्तु तत्र तु न भवति, किं न भवति, वृद्धिर्न भवति। तर्हि तत्र वृद्धिरेव खलु वारणीया तत्र। तत्तु विग्रहावस्थायां वृद्धेः वारणाय ऋते च समासे एतावदेव वार्तिकं पठ्यते चेदपि स्पष्टता भवति खलु। तृतीयाग्रहणस्य प्रयोजनं किम्, तदेव एषः अभिप्रायः पङ्क्तेः। पश्यन्तु, पुनः पठन्तु पङ्क्तिं। समासग्रहणस्य उदाहृतविग्रहवाक्यमेव प्रत्युदाहरणं दर्शितप्रायं, नाम मूले यद् प्रत्युदाहरणं विग्रहवाक्यं यद् लौकिकविग्रहवाक्यं यद् दर्शितं तत् प्रत्युदाहरणं भवत्येव। नाम तत्र वृद्धेः निवारणं वार्तिके केवलं समासे इत्युक्ते सत्यपि, ऋते च समासे इत्युक्ते सत्यपि तत्र वृद्धिः वारिता भविष्यति विग्रहवेलायां। तर्हि तृतीया इत्यंशः कुतः योजनीयः? तृतीया समासे इति किमर्थं योजनीयम्? अथवा विशेषेण तृतीया समासे इत्युक्ते सति किं तत्र प्रयोजनं तत् पृच्छति। किं पृच्छति नाम प्रयोजनं पृच्छति, मूले पृच्छति। पश्यन्तु, तृतीया इति किं नाम, तृतीया इति पदग्रहणं कुतः कृतं? तर्हि तत्र उच्यते परमर्थ इति। मूले उक्तं परमर्थः, तस्य विग्रहः कथं तत्र कथयति, परमश्चासौ ऋतश्च इति कर्मधारयः आदुगुणः। नाम तत्र परमश्चासौ ऋतश्च इति लौकिकविग्रहः, परमसु ऋतसु इति अलौकिकविग्रहः। तत्र कर्मधारये समासः भवति, विशेषणसमासः भवति, विशेषणं विशेष्येण बहुलं। तत्र आदुगुणः अथवा सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः, सत्यं, तेनापि समासः भवितुमर्हति। पूज्यमानत्वम् अस्ति मानवा तद्द्रष्टव्यं ऋत इति शब्दस्य। ऋगतौ इत्यस्मात् शब्दात् क्तप्रत्ययः सति ऋत् इति शब्दः अस्माभिः व्याख्यातः एव। तस्य च अर्थः भवति अस्माकं अन्तःकरणे विद्यमानं स्वाभाविकं सत्यं, सः अर्थः ऋत् इति शब्दस्य भवति। अतः प्रकृते सन्महत्परमोत्तमोत्कृष्टाः इत्यनेनापि कर्मधारयः भवितुम् अर्हेत, यदि तद् पूज्यमानत्वं गम्यमानम् अस्ति। तत्सर्वं भवन्तः समालोचनां समासप्रकरणे कर्तुं शक्ष्यन्ते। सद्यः अत्र कर्मधारयः अस्ति इति तु बुद्धौ स्थापनीयं। कर्मधारयस्य लक्षणम् अपि भवद्भिः श्रुतं स्यात्, तत्पुरुषः समानाधिकरणः कर्मधारयः इति। अस्तु, ततः आदुगुणः नाम एतेन गुणः भवति क्व परम ऋत इत्यवस्थायां यथा कृष्णऋद्धिः कृष्णऋतिः इति भवति, तद्वत् परम ऋत इत्यत्र गुणे सति परमर्थः इति रूपं सिद्ध्यति इत्यर्थः। अत्र पश्यन्तु, अत्र यदि ऋते च समासे इत्येव वार्तिकम् उच्येत तर्हि परमश्चासौ ऋतश्च इत्यत्र पूर्वपदं तृतीयान्तं नास्ति,
अतः अतृतीयान्ते पूर्वपदे सत्यपि ऋतशब्दे परतः प्रकृते वृद्धिः स्यात्। परमार्थः इति अनिष्टः प्रयोगः स्यात्, परन्तु प्रयोगः तु परमर्थः इत्येव अपेक्षितः। अतः यत्र पूर्वपदं तृतीयान्तं नास्ति ऋतशब्दे परतः तत्रापि वृद्धिः मा भूत्। तदर्थं तत्र वार्तिके तत्र तृतीया इति पदनिवेशः कृतः। नाम ऋते च तृतीया समासे, नाम तृतीयान्तेन समासः यत्र जायमानः वर्तते तत्रैव वृद्धिः, न तु तदितरस्थले इत्यर्थः। समीचीनम्। एतावान् विशेषः तत्र ऋते च तृतीया समासे इति वार्तिकगतः भवति। समीचीनम्। अधुना वयम् अग्रिमं वार्तिकं प्रविशामः। अग्रिमं वार्तिकं भवति प्रवत्सतरकं बलवसनदशार्णानां ऋणे इति। वार्तिकस्य पदच्छेदः द्रष्टव्यः। वार्तिके द्वे पदे स्तः। प्रथमं पदं प्रवत्सतरकं बलवसनदशार्णानाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। ऋणे ऋणे इति ऋण इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। एवं खलु? तत्र विग्रहः द्रष्टव्यः। व्याख्यातारं पश्यन्तु आदौ किं कथयति। प्रवत्सतर अग्रे कथयति पञ्चम्यर्थे षष्ठी। नाम अत्र या षष्ठी वर्तते खलु, क्व प्रवत्सतरकम्बलवसनदशार्णानां, वस्तुतः एषा षष्ठी तत्र व्याख्याता कथयति पञ्चम्यर्थे वर्तते। नाम पञ्चम्यर्थे षष्ठी इति। एषा व्यवस्था अपि काचित् विशिष्टा व्यवस्था वेदे वेदाङ्गेषु च भवति। एषः व्यत्ययः इति उच्यते। व्यत्ययव्यवस्थां च वयम् अग्रिमेषु प्रकरणेषु पठिष्यामः। एकं सूत्रमेव वर्तते व्यत्ययो बहुलं। तस्य तादृशाः बहवः केचन प्रकाराः अपि वर्तन्ते। नाम व्यत्ययः कतिविधः, क्व क्व भवति, वेदे क्व क्व भवति। वैदिकी सा व्यवस्था भवति। वार्तिककाराः अथवा अस्माकं सूत्रकाराः ये भवन्ति तेषां वचनस्यापि वेदाङ्गत्वं भवति। नाम व्याकरणस्य वेदाङ्गत्वम् अस्ति एव। अतः तत्र वेदस्य व्यवस्था तैः स्ववचनेषु अपि आचर्यते। अतः एव ते ऋषयः अपि। अतः प्रकृते या षष्ठी अस्ति सा षष्ठी पञ्चम्यर्थे वर्तते, अर्थात् पञ्चम्याः अर्थे षष्ठी वर्तते इति। एतादृशं विधानं कर्तुं सः ऋषिः स्वतन्त्रः भवति। किमर्थं पञ्चम्यर्थे षष्ठीं कृतवान्, कुतः साक्षात् पञ्चमीमेव नोक्तवान्, नाम कुतः प्रवत्सतर्कम्बलवसनदशार्णानां दशार्णेभ्यः इति कुतः न उक्तवान्, कुतः प्रवत्सतर्कम्बलवसनदशार्णानाम् इति षष्ठीं तथा एव षष्ठ्यन्तमेव कुतः उक्तं, पञ्चम्यर्थे षष्ठी व्यत्ययेन कुतः उक्ता, तत्र ऋषिः स्वतन्त्रः। समीचीनम्। अतः वस्तुतः अत्र षष्ठी श्रूयते, परन्तु पञ्चम्याः अर्थः अत्र विद्यमानः अस्ति, तत्र अवधानं कर्तव्यं। समीचीनम्। एवं तर्हि तत्र तदेव तस्मादित्युत्तरस्य इति परिभाषा उपस्थिता भवति। पञ्चमी यदि अत्र अस्ति तर्हि, पञ्चम्याः अर्थो वा अत्र वर्तते यदि तर्हि। अपि च ऋते इत्यत्र तु सप्तमी श्रूयते एव, अतः तत्र तु तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा एव आगत्य कार्यं करोति। एवञ्च तत्र वार्तिकस्य अर्थः एवं भवति। कथं भवति? प्रवत्सतर
कम्बल वसन दश ऋण व्याख्यानं पश्यन्तु। एतेषां ऋणशब्दे परे एवं खलु, अथवा एतेभ्यः ऋणशब्दः यदा परे भवति तदा यथा षष्ठ्यर्थे पञ्चमी इत्युक्तं खलु, पूर्वपरयोः अचोः वृद्धिरेकादेशः स्यात् इत्यर्थः। नाम वृद्धिरेकादेशो भवति इत्यर्थः। नाम अत्र पूर्वं विद्यमानानि पदानि अथवा पूर्वपदत्वेन विद्यमानानि पदानि अथवा शब्दाः भिन्नाः भिन्नाः वर्तन्ते। कति सन्ति? प्र वत्सतर कम्बल वसन दश ऋण, षट् एते शब्दाः वर्तन्ते। परतः अत्र यः शब्दः नाम उत्तरपदत्वेन यः शब्दः अत्र भविष्यति सः तु एकः एव। कः? ऋणशब्दः एव सः भवति। अतः वयं प्रवत्सर इत्यादीन् इत्यादिषु विद्यमानम् एकमेकं शब्दं गृहीत्वा ततः परतः ऋणशब्दम् उपस्थापयन्तः उदाहरणानां सिद्धिं कुर्मः। तत्र किं कथयति? मूले व्याख्याता कथयति प्रारणमिति। मूले उदाहरणं दत्तं खलु, प्रारणम् एवं खलु कथयति। प्रगतं ऋणम् इति विग्रहे कथं तस्य विग्रहः कर्तव्यः? प्रगतं ऋणम् इति विग्रहे प्रादयो गताद्यर्थे प्रथमया इति कति समासः? नाम एतेन गतिसमासः तत्र विधीयते। एतद्वार्तिकं वयम् अग्रे पठिष्यामः। समीचीनं। समासस्य समग्रा प्रक्रिया भवति। लौकिकविग्रहः, अलौकिकविग्रहः, समासः, प्रातिपदिकसंज्ञा, सुब्लुक्, ततः स्थितिः लभ्यते या तां स्थितिं लिखन्नस्ति व्याख्याता। किं लिखति? प्रऋणम् इति स्थिते गुणं बाधित्वा, गुणः प्राप्तः खलु आदुगुणः इत्यनेन, यथा कृष्णवृद्धिः इत्यत्र गुणं बाधित्वा अनेन वार्तिकेन वृद्धिः आकारः नाम वृद्धिवर्णः आकारः लभ्यते इत्यर्थः। रपरत्वम् उरन् रपरः इति परिभाषाबलात् एषा वृद्धि रपरः सती प्रवर्तते अथवा अयम् आकारः रपरः सन् प्रवर्तते इत्यर्थः। आकारः वृद्धिः खलु, अतः अतः किं भवति? प्र प र आर्णं मेलनेन प्रारणम् इति। कः अर्थः? प्रगतं ऋणम् इत्यर्थः। समीचीनम्। अग्रे अग्रिमः शब्दः कः वर्तते? पूर्वपदत्वेन यः ग्राह्यः इति चेत् वत्सतर इति शब्दः अग्रिमः। तच्छब्दविषये कथयति। किं कथयति? वत्सतरः शिशुवत्सः। शिशुवत्सः यः भवति, लघुवत्सतरः यः भवति, लघुगोशावकः यः भवति, अथवा शिशुवत्सः नाम तादृशः वत्सः यः शैशवावस्थायां वर्तते, सः शिशुवत्सः वत्सतरः भवति अथवा वत्सतरः शिशुवत्सः भवति। समीचीनं। तस्य ऋणं नाम वत्सतरस्य ऋणम् इति। वत्सतरार्णम् इति अस्माभिः उदाहरणं साधनीयं। तत्र मूले पश्यन्तु, वत्सतरार्णमित्यादि इति खलु मानवः। अतः वत्सतरस्य ऋणमिति लौकिकविग्रहः, वत्सतरङ्गस् ऋणसु इति अलौकिकविग्रहः, षष्ठीसमासः, प्रातिपदिकसंज्ञा सुब्लुक्, वत्सतर ऋण इत्यवस्थायां वत्सतर ऋण इत्यवस्थायां पूर्वपरयोः गुणः प्राप्तः नाम अकार ऋकारयोः गुणः प्राप्तः, परन्तु अनेन वृद्धिर्जायते। अतः वत्सतरार्णम् इति प्रयोगः सिद्ध्यति। समीचीनम्। एवमग्रेपि द्रष्टव्यं नाम अन्यानि अपि उदाहरणानि द्रष्टव्यानि। कः तत्र अग्रिमः शब्दः? यः पूर्वपदत्वेन ग्राह्यः कम्बल इति शब्दः। अतः कम्बलस्य ऋणं, कम्बलाय ऋणं वा किमपि एवमेव गत उदाहरणेपि वत्सतरस्य ऋणम् अथवा वत्सराय ऋणं वा इत्यपि वयं सङ्गतिं दृष्ट्वा सन्दर्भं च दृष्ट्वा तत्र विग्रहं कर्तुं शक्नुमः। एवं खलु। अतः कम्बलस्य ऋणं कम्बलार्णं पूर्वपरयोः वृद्धिरेकादेशो भवति। वसनस्य ऋणं
वसनार्णं वसन ऋण इत्यवस्थायां पूर्वपरयोः स्थाने वृद्धिरेकादेशो भवति वसनार्णं समीचीनं। तत्र अग्रे शब्दः वर्तते दश इति शब्दः खलु। तद्विषये कश्चन विशेषः व्याख्यात्रा उक्तो न दृश्यते। तेन तु तत्र उच्यते ऋणस्य अपनयनाय यदन्यद् ऋणं क्रियते तदृणार्णं खलु। अतः तत्र वसनशब्दानन्तरं ऋणशब्दः क्वचित् दृश्यते। पाठभेदः अपि अस्ति वार्तिके। तत्र गतपृष्ठे यदि भवन्तः पश्यन्ति नाम मूले प्रवत्सतरकम्बलवसनदशार्णानां इति तत्र पादटिप्पण्यां सम्पादकः लिखति। यत् पुस्तकं मम सविधे अस्ति मोतिलाल् बनारसीदासतः प्रकाशितं। किं लिखति तत् पश्यन्तु, तत्रापि दृष्टिः भवतु, विषयः इतोपि स्फुटः स्यात्। पादटिप्पण्यां पश्यति किं लिखति पश्यन्तु। अन्यत्र तु वसनार्णदशानां ऋणे इति पाठः उपलभ्यते। नाम वार्तिकम् एवं नास्ति यथा अत्र पठितं मूले किं प्रवत्सतरकम्बल वसनदशार्णां वसनदशार्णानां ऋणे इति खलु पाठः अस्ति। अत्र अन्यत्र पाठः कथं दृश्यते तत् पादटिप्पण्यां किमुक्तवान् वसनार्णदशानां ऋणे इति पाठः उपलभ्यते। अग्रे कथयति उदाहरणानुरोधेनापि स एव युक्तः इति प्रतिभाति। नाम ग्रन्थकारेण यथा उदाहरणानि दत्तानि सन्ति तत्र वस्तुतः वसनशब्दानन्तरं ऋणशब्दस्य एव उदाहरणं दत्तम्। अतः वसनशब्दानन्तरं मूलवार्तिके अपि ऋणशब्दः एव पठनीयः इत्यर्थः। मूलवार्तिके अत्र मूले किं दृश्यते, वसनशब्दानन्तरं दशशब्दः दृश्यते। वस्तुतः ऋणशब्दः पश्चात् अस्ति। प्रवत्सतरकम्बलवसनार्णदशानां ऋणे इति वस्तुतः वार्तिकपाठः भवेत् इति। परन्तु किं कथयति तत्र पादटिप्पणी कर्ता किं कथयति, परम् एतट्टीकानुरोधेन अयं पाठः स्थापितः। किं टीकानुरोधेन? बालमनोरमा इति टीकानुरोधेन एतादृशः पाठः अत्र अस्माभिः स्थापितः इति कथयति। एवं खलु। यतः एषः परन्तु एषः अपि ऋणशब्दस्य विषये आदौ एव कथयन् खलु वर्तते। ऋणस्येति तत्र मूले किमुक्तं, ऋणस्य अपनयनाय यद् अन्यद् ऋणं क्रियते तद् ऋणार्णं। नाम ऋणशब्दे परतः, ऋण इत्यस्मात् शब्दात् ऋणशब्दे परतः वृद्धिरेकादेशं कृत्वा ऋणार्णम् इति शब्दः यः अथवा इति पदं यत् सिद्ध्यति, इति प्रयोगः यः सिद्ध्यति, तस्य अयमर्थः भवति। कः अर्थः? ऋणस्य अपनयनाय यदन्यद् ऋणं क्रियते तद् ऋणार्णम् इति। अस्तु, व्याख्यातारम् अनुसरामः। ततः परं व्याख्याक्रममपि दृष्ट्वा अस्माकम् अयं विवेकः भविष्यति। नाम कः पाठः सङ्गतः, नाम तत्र ऋणशब्दः देशादिभिः शब्दैः पूर्वं पठनीयः वा क्षन्तव्यः। देश न दश, वार्तिके विद्यमानात् दश इति शब्दात् पूर्वं ऋणशब्दः पठनीयः वा अथवा ऋणशब्दात् परतः दशशब्दः पठनीयः वा इति सर्वान्ते निर्णेष्यामः। सद्यः वार्तिकक्रमानुसारम् अग्रे प्रविशामः, व्याख्यातुः क्रमानुसारम् अग्रे प्रविशामः। किं कथयति? गुणं बाधित्वा अनेन अस्तु एतत् जातं। एवम् अग्रेपि द्रष्टव्यम् इति उक्त्वा अग्रे उदाहरणानि कथयन्नस्ति। कः व्याख्याता? नाम सः इतः पूर्वं किं व्याख्यातवान्? ततः पूर्वमेका पङ्क्तिः अस्ति खलु, वत्सतरम् अधिकृत्य वा तदग्रहणार्थं वा यद् ऋणं गृह्यते तद् वत्सतरार्णम्। सम्यक् सम्यक्।
तद् व्याख्यातुः क्रमः एषः एव। नाम वत्सतरारणम् इत्यस्य अर्थं कथयन्नस्ति। नाम वत्सतरम् अधिकृत्य अथवा तद्ग्रहणार्थं, नाम वत्सरः ग्राह्यः मया अथवा वत्सरः क्रेतव्यः वा अथवा यत्किमपि, यत् ऋणं गृह्यते तद् ऋणं वत्सतरारणं भवति। एवमेव अग्रिमः शब्दः कम्बलशब्दः खलु पठितः, तत्रापि नाम एवमेव अग्रेपि द्रष्टव्यं। नाम इतः अग्रे ये शब्दाः वर्तन्ते तेषां शब्दानां सन्दर्भे अपि एतादृश एव विग्रहः कर्तव्यः इत्यर्थः। तर्हि तत्र कः विग्रहः? कम्बलम् अधिकृत्य वा तद्ग्रहणार्थं वा यद् ऋणं गृह्यते तद् कम्बलारणम् इति मूले नास्ति। अहम् अत्र यथा गतपङ्क्तिः वर्तते तद्वत् तत्र शब्दपरिवर्तनं कृत्वा कथयन्नस्मि तावदेव। यतः सर्वोपि विषयः एतेन स्फुटीकृतः एवम् अग्रे द्रष्टव्यं नाम इत्युक्त्वा, नाम एवं रीत्या अग्रे अपि व्यवस्था द्रष्टव्या इत्यर्थः। एवमेव वसनम् अधिकृत्य वा तद्ग्रहणार्थं वा यद् ऋणं गृह्यते तद् वसनारणं। समीचीनम्। अग्रे कथयति आदिशब्देन, नाम तत्र मूले उक्तं खलु वत्सतरारणम् इत्यादि। आदिशब्देन कम्बलारणं, वसनारणं, दशारणं, ऋणारणं च गृह्यते। तदेव एतया पङ्क्त्या एव ज्ञायते यत् एषः अस्य पुरतः यः पाठः वर्तते तस्मिन् पाठे वसनशब्दानन्तरं दशशब्दानन्तरं ऋणशब्दः वर्तते। ऋणशब्दः सर्वान्ते वर्तते। अतः एतत् टीकानुरोधेन एव अत्र एषः पाठः सम्पादकेन कृतः। कः? प्रवत्सतरकम्बलवसनदशारणानां ऋणे। क्वचित् पाठः भिन्नः दृश्यते, नाम वसनारणदशानां ऋणे एवं रीत्या पाठः दृश्यते। यद्यपि तत्र मूले अपि अयमेव पाठः सम्मतः वर्तते इति कथयति। कुतः? यतः मूले ऋणशब्दस्य पूर्वम् अन्वाख्यानं कृतम् अथवा ऋणशब्दस्य विवेचनं पूर्वं कृतं, पश्चात् दशशब्दस्य विवेचनं कृतं वर्तते। अतः मूलानुरोधेनापि दशशब्दः अनन्तरं पठनीयः, ऋणशब्दः पूर्वं पठनीयः। क्व? वार्तिके। अतः व्याख्यातुः सविधेयः पाठः, सः पाठः न मूलसङ्गतः। मूलेन तस्य सङ्गतिर्न जायते। मूलक्रमः तु भिन्नः एव वर्तते। अतः वार्तिके दशशब्दः पश्चात् ऋणशब्दश्च आदौ पठनीयः। परन्तु बालमनोरमा-टीकानुसारेण एषः पाठः अत्र सम्पादकैः कृतः वर्तते। यद्यपि पाठभेदः अत्र अस्ति, यद्यपि सत्यमिदमेव नाम तर्कसङ्गतम् इदमेव यत् ऋणशब्दः आदौ ततः परं दशशब्दः अनन्तरं। यतः सर्वान्ते दशशब्दविषये कथयति मूले, अतः ऋणशब्दः एव आदौ व्याख्यातव्यः इति भवतु। अग्रे कथयति ऋणस्येति। न ततः पूर्वं किं कथयति? ऋणारणम् इति च गृह्यते। तदनन्तरं कथयति सर्वत्र षष्ठीसमासः। तदेव वत्सतरस्य ऋणं, वसनस्य ऋणं, कम्बलस्य ऋणं, वसनस्य ऋणं। तत्र दशशब्दः यः वर्तते सः तत्रापि षष्ठ्यन्ततया एव समासः कर्तव्यः इत्यर्थः। तत्र विग्रहः कथं प्रदर्शनीयः इति चेत् दशशब्दविषये वस्तुतः विग्रहः मूले अग्रे वक्ष्यते एव, परन्तु दशशब्दात् पूर्वं तु षष्ठ्यन्ततया एव समासः कर्तव्यः इत्यर्थः। सर्वत्र षष्ठीसमासः। सर्वत्र नाम ऋणशब्दं यावन्तः शब्दाः सन्ति तत्र षष्ठीसमासः। दशशब्देन सह कथं समासः कर्तव्यः तत्तु अग्रे ज्ञास्यते, अचिरेण ज्ञास्यते। कथयति अग्रे ऋणशब्दस्य ऋणशब्दे परतः कथम् अन्वयः इत्यतः आह। नाम ऋणशब्दे परतः कथं सम्बन्धः भवति मिथः, अन्वयः कथं तस्य, नाम तत्र अन्वयः भवतु एतदर्थं स्पष्टीकुर्वन् कथयति। अन्वयः स्फुटः ज्ञातः भवतु, सम्बन्धः शब्दगतसम्बन्धः स्फुटः ज्ञातः भवतु, तदर्थं कथयति किं ऋणस्येति।
मूले उक्तं खलु ऋणस्य अपनयनाय यदन्यद् ऋणं क्रियते तद् ऋणार्णम्। मया कस्माचित् 100 रूप्यकाणि स्वीकृतानि। इदानीं केनचन कारणेन अथवा मम असामर्थ्येन वा तस्य ऋणं प्रत्यर्पयितुं न शक्नोमि। अतः तेन तु स्वकीयं धनं स्वीकर्तव्यमेव। अतः मया किं क्रियते, अहं तत्र अन्यस्मात् कस्माचित् 100 रूप्यकाणि पुनः ऋणत्वेन स्वीकृत्य प्राक्तनं ऋणम् अर्पयामि। अतः ऋणस्य अर्पणाय अन्यस्मात् स्वीकृतं यद् अन्यत् ऋणं तद् अन्यद् ऋणं ऋणार्णं भवति इत्यर्थः। ऋणस्यापि उपरि ऋणं ऋणार्णम् इति उच्यते। अतः एवं रीत्या अत्र सम्बन्धः अथवा मितः अन्वयः शब्दानां ज्ञातव्यः इति इत्यर्थः। ऋणस्य अपनयनाय यदन्यद् ऋणं क्रियते तद् ऋणार्णं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति देशनदीविशेषयोः कथं दशार्णशब्दप्रवृत्तिः इत्यत आह। दशार्णशब्दः वर्तते, सः देशार्थे अपि उच्यते, नाम देशवाचकोऽपि वर्तते दशार्णशब्दः, नदीवाचकः अपि वर्तते। समीचीनम्। इदानीं दशशब्दात् परतः ऋणशब्दः यदा भवति तदा वृद्धिरेकादेशः भवति इत्यस्य उदाहरणम् इदानीम् अस्माभिः पठनीयं वर्तते। एतावता तु इतः पूर्वं ये शब्दाः पठिताः तत्र सर्वत्र अस्माभिः गुणं प्रबाध्य वृद्धेः विधानं दृष्टमेव, परन्तु इदानीं तु तत्र देशशब्दात् परतः ऋणशब्दस्य अर्थविषये अपि चर्चा कर्तव्या वर्तते। यद्यपि तत्र गुणं प्रबाध्य वृद्धिरेव भवति इति तु विषयः स्फुट एव। किं कथयति, देशनदीविशेषयोः कथं दशार्णशब्दप्रवृत्तिरित्यतः ऋणशब्द इति मूले पश्यन्तु। ऋणशब्दः ततः अपि पूर्वम् उदाहरणानि दत्तवान् खलु मूले किं दशार्णो देशः, दश ऋण गुणं प्रबाध्य वृद्धिः भवति, दशार्ण इति भवति। दशार्ण इत्यत्रापि तथैव, दशार्णः चेत् देशः, दशार्णा चेत् नदी। अतः कथं तत्र ऋणशब्दस्य देशवाचकत्वं नदीवाचकत्वं च भवति, न कस्य शब्दस्य, दशार्णशब्दस्य। अतः तत्र कथयति ऋणशब्दे इति, ऋणशब्दः इति मूले पश्यन्तु। ऋणशब्दो दुर्गभूमौ जले च इत्युच्यते। दुर्गस्य भूमिः दुर्गभूमिः, दुर्गः नाम दुश्शकतया गम्यः भवति, दुर्गमे स्थाने निर्मितः भवनविशेषः सः दुर्गः इत्युच्यते। अतः तद्गतभूमिः दुर्गभूमिः या भवति सा तस्याः दुर्गभूमेः अपि वाचकः कश्चन शब्दः ऋणशब्दः भवति। नाम दुर्गभूम्यर्थे अपि ऋणशब्दः व्यवह्रियते इत्यर्थः। अग्रे कथयति जले च, जलार्थे अपि तत्र ऋणशब्दः भवति। तर्हि एतदुक्तं, नाम ऋणशब्दस्य अर्थः उक्तः। अधुना आगच्छन्तु व्याख्यानं प्रति। किं कथयति, तथा च दशऋणानि दुर्गभूमयः यस्मिन् देशे सः दशार्णः देशविशेषः इति। दश ऋण एवं विग्रहः कर्तव्यः। दशऋणानि यस्मिन्, सः दशार्णः बहुव्रीहिः अस्ति, अतः दश जस्, दशन् जस्, दशन् इत्यत्र संख्यावाचकशब्दः खलु, दशन् जस् ऋण जस् इत्यवस्थायां तत्र प्रातिपदिकसंज्ञा सुब्लुक् दशन् ऋण इति अवशिष्यते। समासः अनेकमन्यपदार्थ इत्यनेन बहुव्रीहिसमासः तदेव। दशन् ऋण इत्यवस्थायां समासानन्तरं वस्तुतः प्रातिपदिकसंज्ञा, तदनन्तरं सुब्लुक्,
दशन् ऋण् इत्यवस्थायां न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति, दश ऋण् इति भवति। ततः गुणं प्रबाध्य वृद्धिः भवति। दशार्ण सुसस्य ऋत्विसर्गे सति दशार्णः इति प्रयोगः सिद्धः भवति। समीचीनं। तत्र कथयन्नस्ति दशऋणानि अर्थात् दुर्गभूमयः यस्मिन् देशे सः दशार्णः देशविशेषः भवति इति। नाम सः देशविशेषः दशार्णः इति नाम्ना उच्यते इत्यर्थः। समीचीनम् इति तु देशविशेषे उक्तम्। अग्रे पश्यन्तु। दशार्णा नदी इत्यस्य विग्रहः उच्यते। दशविधानि ऋणानि अर्थात् जलानि, ऋणशब्दः जलार्थे अपि वर्तते। दशविधानि ऋणानि अर्थात् जलानि यस्यां नद्यां, नद्यां बहुविधानि जलानि मिश्रितानि भवन्ति खलु। क्वचिदेव पार्श्वे प्रपातः भवति, तस्य जलमपि भवति, नद्याः स्वकीयमपि जलं भवति। ग्रामान्तरात् आगच्छन्ती अस्ति काचित् कूल्या, तस्याः कूल्यायाः अपि जलं तत्र मिश्रितं भवति। कस्यचित् औद्योगिकक्षेत्रस्य जलं तत्र मिश्रितं भवति। कश्चन आगत्य कुतश्चित् आगत्य कीदृशं वा अन्यविधं वा जलं तत्र मिश्रितं करोति, यथा गङ्गादयः नद्यः वर्तन्ते। अतः तादृशी या नदी यस्यां दशविधानि ऋणानि अर्थात् जलानि वर्तन्ते, सा नदी दशार्णा नदी भवति इत्यर्थः। एवं पञ्चार्णा अथवा सप्तार्णा एतादृशी अपि तत्र काचित् रूढिः यदि अस्ति तर्हि तत्रापि वयम् एवं रीत्या तत्र विग्रहं दर्शयितुं शक्नुमः। समीचीनम् इति एतावान् विशेषः एतद्वार्तिकगतः वर्तते। एवञ्च एतावता विवरणेन अस्माभिः वृद्धिविधानम् एत्येधत्यूट्सु इति सूत्रान्तर्गतत्वेन दृष्टम्। एवं खलु। एत्येधत्यूट्सु इति सूत्रानन्तरमेव इमानि सर्वाणि अपि वार्तिकानि अस्माभिः आरब्धानि। अक्षादूहिन्यामुपसङ्ख्यानं, ततः स्वादीरेरिणोः, ततः प्रादुहोढोढ्यैषैष्येषु, तत्र च ऊढशब्दव्याजेन अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्यपि दृष्टं। ततश्च तत्र ऋते च तृतीया समासे, तदनन्तरम् इदं वार्तिकं प्रपत्सतर्कम्बलवसनदशार्णानां ऋणे इति। यद्यपि वृद्धेः समग्रमपि विधानम् एतावता समाप्तिं न गतं वर्तते, इतोपि तत्र द्वित्राणि सूत्राणि पठनीयानि वर्तन्ते अस्माभिः। ततः परम् अग्रिमः सन्धिः प्रवेक्ष्यते। अग्रिमं सूत्रं भवति वृद्धिविधायकमेव। तच्च सूत्रम् इत्थं भवति उपसर्गाद्वृत्तिधातौ इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। उपसर्गात् पञ्चमी विभक्तेः एकवचनम् अस्ति। ऋति इति सप्तमी विभक्तेः एकवचनम् अस्ति। कस्य शब्दस्य? ऋत् इति शब्दस्य तपरकरणं तत्र वर्तते। कस्मात्? ऋ इति स्वरात्, स्वराक्षरात् तपरकरणं। तपरकरणस्य च वयं फलं जानीमः, तपरस्तत्कालस्य इति। ततः धातौ इति सप्तमी विभक्तेः एकवचनान्तः प्रयोगो भवति। एवं खलु। कस्य कस्य अनुवर्तनं भवति तत्सर्वम् अधुना द्रष्टव्यम् अस्ति, व्याख्याता कथयति। परन्तु ततः पूर्वं तत्स्मरन्तु। उपसर्गात् इति पञ्चमी खलु श्रूयते, अतः तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थितिः भवति। ऋति इति सप्तमी अस्ति, अतः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषायाः उपस्थितिः भवति। ऋति इत्यस्य विशेषणं धातौ इति भवति।
अतः तदादिविधिः अत्र भविष्यति, अग्रे ज्ञास्यते, पठिष्यते। अस्तु, अत्र अनुवृत्त्यादिविचारः सर्वोपि अस्माभिः अग्रिमे पाठे करिष्यते। अद्य तावत् अस्य सूत्रस्य पदच्छेदमात्रम् अस्माभिः दृष्टम्। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अच्सन्धिप्रकरणस्यास्य अस्माकं क्रमे एषः 38 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।